ओम श्री परमात्मने नमः। गीताभ्यासे 11-55 मत्कर्म कृन् मत्परमो मत्कर्म कृन् मत्परमो मद्भक्त संगवर्जितः। पदच्छेदे मत्कर्म कृत् मत्परमः मद्भक्तः संगवर्जितः। निर्वैरः सर्वभूतेषु यस्य मामेति पाण्डव। पदच्छेदे निर्वैरः सर्वभूतेषु यः सः माम् एति पाण्डव. वाक्यांशशः विश्लेषणम्. I have the columns here. अनुक्रमाङ्कः, कर्तृपदीयाः, कर्मपदीयाः, अन्ये सुबन्ताः, विधेयाः, अव्ययानि, कृदन्ताः, तिङन्ताः. पाण्डव यः मत्कर्मकृत् मत्परमः मद्भक्तः संगवर्जितः सर्वभूतेषु नैर्वैरः भवति सः माम् एति. So altogether it is one sentence only. 1A, 1B, 1C, we can say that. अन्वयशः शब्दाभ्यासः. पांडव, पांडव, सन ऑफ पांडु. विशेषणम्. अत्र पुल्लिंगं संबोधनम् एकवचनम्. यः मत्कर्मकृत् मत्परमः मद्भक्तः संगवर्जितः सर्वभूतेषु निर्वैरः भवति. यः यत् सर्वनाम. अत्र पुल्लिंगं प्रथमा एकवचनम्. मत्कर्मकृत् विशेषणम्. अत्र पुल्लिंगं प्रथमा एकवचनम्. मम कर्म इति मत्कर्म अथवा मह्यं कर्म इति मत्कर्म. मम अथवा मह्यम अस्मत् सर्वनाम. So I have not detailed it. Mama can be both, can be say sixth. Mama me. Mama is षष्ठी एकवचनम. मह्यम is चतुर्थी एकवचनम. कर्म, कर्मन् नपुंसकलिंगम. अत्र द्वितीय एकवचनम. कृत, कृत adjective. Kru, quip, generally at the end of compound. Accomplisher, doer, maker, performer. So papakrit, punyakrit, karmakrit. Masculine, a class of affixes, krut, to form derivatives, nouns, adjectives, etc. from roots. A word so formed. Krit grahane gratikarak purvasyapi grahanam. This is from Pranini Shekharam. मत्परमः, मत्परम विशेषणम्. अत्र पुल्लिंगं प्रथमा एकवचनम्. अहं परमः यस्मै सः मत्परमः बहुव्रीहि. परमः, परम, मोस्ट एक्सलेंट विशेषणम्. अत्र पुल्लिंगं प्रथमा एकवचनम्. मद्भक्तः, मद्भक्त विशेषणम्. अत्र पुल्लिंगं प्रथमा एकवचनम्. मम भक्तः इति मद्भक्तः षष्ठी तत्पुरुषः. भक्तः भज धातोः क्तविशेषणं भक्त, डिवोटी. अत्र पुल्लिंगं प्रथमा एकवचनम्. संगवर्जितः, संगवर्जित विशेषणम्. अत्र पुल्लिंगं प्रथमा एकवचनम्. संगात् वर्जितः इति संगवर्जितः पंचमी तत्पुरुषः. संगात्, संग, अटैचमेंट. पुल्लिंगं पंचमी एकवचनम्. वर्जितः वर्ज धातोः क्तविशेषणं वर्जित, डिसोसिएटेड. वृज, वृजीं, वर्जने. To avoid, to abandon, to leave. अदादिः द्वितीयगणीयः आत्मनेपदी सकर्मकः सेट. अथवा वृज वृजीं वर्जने, to avoid, to abandon, to leave behind. रुधातिः सप्तमगणीयः परस्मैपदी सकर्मकः सेट. संगवर्जितः डिवाइड ऑफ अटैचमेंट. सर्वभूतेषु, सर्वभूत विशेषणम्. अत्र नपुंसकलिंगं सप्तमी बहुवचनम्. सर्वाणि भूतानि इति सर्वभूतानि कर्मधारय. भूतानि, भूधातोः क्तविशेषणं भूत. व्हाट हैज बीन क्रिएटेड, क्रिएशन. भू सत्तायां, टू एग्जिस्ट, टू बिकम, टू बी, टू हैपन. भादिः प्रथमगणीयः परस्मैपदी अकर्मकः सेट. निर्वैरः, निर्वैर, वन फ्रॉम whom enmity is gone विशेषणम्. अत्र पुल्लिंगं प्रथमा एकवचनम्. निर्गतं वैरं यस्मात् सः निर्वैरः बहुव्रीहि. भवति भूधातोः लटि प्रथमपुरुषः एकवचनम्. भू has been already detained here. भू सत्तायाम्.
सः माम् एति, सः तत् सर्वनाम, अत्र पुल्लिङ्गं प्रथमा एकवचनं, माम् अस्मत् सर्वनाम द्वितीया एकवचनम्, एति इ धातोः लटि प्रथमपुरुषः एकवचनम्, इन् गतौ टु गो, अदादिः द्वितीयगणीयः परस्मैपदी सकर्मकः अनिट्। अन्वयार्थः ओवरऑल मीनिंग, पांडव ओ सन ऑफ पांडु, यह मत्कर्मकृत, he who works for me, or he who does all work as my work. Mat Paramaha accepts me as the supreme goal. Mat Bhaktaha is devoted to me. Sangha Varjitaha is devoid of attachment. Sarva Bhuteshu Nirvairaha Bhavati is free from enmity towards all beings. Saha Mameti, he attains me. Chando Visheshan. मत कर्म कृत मत परमो, मत कर्म कृन मत परमो, अष्टाक्षराणि, मत मत पर, मत कर्म कृ मत पर, एतेषां मात्राः द्वे बिकॉज ऑफ प, एका एका, मत भक्त संगवर्जितः अष्टाक्षराणि, गवर्जि एतेषां मात्राः एका द्वे एका, न वर्जि गुड, निर्वैर सर्वभूतेषु अष्टाक्षराणि, सर्वभूते एतेषां मात्राः एका द्वे द्वे, यस्य मामेति पाण्डव अष्टाक्षराणि, ति पाण्डव एतेषां मात्राः एका द्वे एका, प्रथमे पादे अपवादः, इट शुड हैव बीन 1 2 2, अन्यथा अस्मिन् एकादशाध्याये पंचपंचाशत्तमे श्लोके अनुष्टुप छंदः स्वाध्यायः नोट्स ऑफ सेल्फ स्टडी. The words mat karmakrit, mat paramah, mat bhaktah are synonymous with manmanabho, mad bhakto, madhyaji, mam namaskuru, mame vaishyasi yuktvainam, atmanam matparayanah. 9-34. This one is the last shloka of this Vishwarup Darshan Yoga Nama Ekadashodhyaya. This one also is last shloka of Navamodhyaya. In the last shloka of many adhyayah, there is mention of final beatitude, though in different words. See, Brahma Nirvana Bruchati, 2-72, Yogam Atishta, 4-42, Shantim Bruchati, 5-29, Same Yukta Tamo Mataha, 6-47, Te Vidur Yukta Chaitasaha, 7-30, योगी परम स्थानोपैति चाद्यम 8-28, मामे वैश्यसि 9-34, and saha mameti 11-55. The advocacy nirvaira sarvabhuteshu is very challenging. Don't we get easily annoyed when a mosquito hums at our ear? Or can one stay fearless on sighting a cobra? This advocacy Nirvaira Sarvabhuteshu has been mentioned earlier also. See, Sarvabhutatma Bhutatma, an adjective for one who is Yoga Yuktaha, that is a yogi. Yoga Yukto Vishuddhatma Vijitatma Jitendriyaha Sarvabhutatma Bhutatma Kurvan Napina Lipyate 5-7. It comes to mind that I should do a compilation of all the attributes of a yogi, which will become as comprehensive a study of the philosophy of yoga advocated in Gita. As such, the title of every adhyaya of Gita is this yoga, that yoga, and us. There is the mention Tasmad Yogi Bhavarjuna 6-46. Easier said than done. Here we come to the end of Vishwarupa Darshan Yogo Nama Ekadashodhyaya. Shubhamastu.